श्री अरुणाचलाष्टकम् दर्शनादभ्रसदसि जननात् कमलालये काश्यां तु मरणान्मुक्तिः स्मरणादरुणाचले करुणापूरितापाङ्गं शरणागतवत्सलम् तरुणेन्दुजटामौलिं स्मरणादरुणाचलम् समस्तजगदाधारं सच्चिदानन्दविग्रहं सहस्रार्थसोपेतं स्मरणादरुणाचलम् काञ्चनप्रतिमाभासं वाञ्छितार्थफलप्रदं मां च रक्षसुराध्यक्षं स्मरणादरुणाचलम् बद्धचन्द्रजटाजूट मर्धनारीकलेबरं वर्धमानदयाम्बोधिं स्मरणादरुणाचलम् काञ्चनप्रतिमाभासं सूर्यकोटिसमप्रभं बद्धव्याघ्रपुरीध्यानं स्मरणादरुणाचलम् शिक्षयाखिलदेवारी भक्षितच्वेलकन्धरं रक्षयाखिलभक्तानां स्मरणादरुणाचलम् अष्टभूतिसमायुक्त मिष्टकामफलप्रदं शिष्टभक्तिसमायुक्तान् स्मरणादरुणाचलम् विनायकासुरादक्षं विष्णुब्रह्मेन्द्रसेवितं विमलारुणपादाब्जं स्मरणादरुणाचलम् मन्दारमल्लिकाजाति कुन्दचम्पकपङ्कजैः इन्द्रादिपूजितां देवी स्मरणादरुणाचलम् सम्पत्करं पार्वतीशं सूर्यचन्द्राग्निलोचनं मन्दस्मितमुखाम्भोजं स्मरणादरुणाचलम् इति श्री अरुणाचलाष्टकं सम्पूर्णम्।